त्रवस्तमं ज्येष्ठराजं ब्रह्मजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं देवीं वाजमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमोद्गन्धुहानाधेर्वागस्मानुपसुष्टुदयतु अयं मुहूर्तः सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां भवानां ग्रहाणाम् अत्यन्त आनुकूल्यफलसिद्धिरस्तु इस्यो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वत्र जयमङ्गलं वागीशाद्यास्सु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याश्शिष्टं नमामि गजाननं शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेन्द्रयुगं स्मरामि यत्र योगीश्वरः कृष्णो लाभस्तेषां जयस्तेषां कुतस्तेषां वापदामवहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यगे देवनारायण नमोस्तुते न्याः फलनिर्व्याहृतापुष्पाया स्तोत्रफलदानसकलफलाभाञ्जलस्तु अयं मुहूर्तः सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां भवानां श्री उमामहेश्वराभ्यां नमः श्री वाणी हिरण्यगर्भाभ्यां नमः श्री सती पुरन्दराभ्यां नमः श्री अरुन्धती वसिष्ठाभ्यां सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः नमस्करोमि आचम्य ओम केशवाय स्वाहा ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अथोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्मसमारभे ओम भूः प्राणायामं नमः ओम भूः ओम भुवः ओम शुभः ओम महः ओम जनः ओम तपः ओम सत्यं ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे कृष्ण शुक्लपक्षे एकादश्यां महापर्वदिने वासरः वासरस्तु एकादश्यां महापर्वदिने वासरः वासरस्तु सकुटुम्बस्य श्री महाकाली श्री महालक्ष्मी श्री महासरस्वती देवता स्वरूपिणी श्री महाचंडी हरदेवता परिपूर्ण अनुग्रह सिद्ध्यर्थं श्री चंडी पराभट्टारिका प्रसाद सिद्धिद्वारा मम सकुटुम्बस्य सकल श्रेयोभिवृद्ध्यर्थं मम ज्येष्ठकुमारस्य जयकृष्णनामधेयस्य अस्य विशेषेण भगवती श्री महाचंडी हरदेवता प्रसाद सिद्धिद्वारा सकल दुर्व्यसन विमोचन द्वारा अस्य परिपूर्णतः सुगुण अनेक संपत्ति पूर्वकं महदैश्वर्य प्राप्ति द्वारा समाज सेवा अभ्युदय सिद्धि योग्यता प्राप्त्यर्थं व्यापारेषु अखंड कोटिलाभ प्राप्त्यर्थं मम द्वितीय कुमारस्य हरिकृष्णनामधेयस्य तद्धर्मपत्न्याः मीनाक्षी श्रीललिता नामवत्याः अस्य अनयोः दंपत्योः
कुमारस्य कृष्णमुरारी नामधेयस्य मम ज्येष्ठ पौत्रिकायाः कृष्णप्रिया नामवत्याः मम पितुः पालकुल गोत्रोद्भवस्य आलवाय गुरवయ్య नामधेयस्य सकुटुम्बस्य मम संपूर्णतः देह आरोग्यता सिद्ध्यर्थं मम सकुटुम्बस्य क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मम समस्त संकल्पित कार्येषु सर्वव्यवहारेषु सर्वविध प्रतिबंधक निवृत्ति द्वारा सर्व प्रातिकूल्य निवृत्ति द्वारा सर्वधा स्वानुकूल्य परत्वेन सकल कार्येषु निर्विघ्नता सिद्धिपूर्वकं सकल कार्य दिग्विजयता सिद्ध्यर्थं मम शत्रुजनानां शत्रुपरिवारजनानां शत्रुप्रेरितजनानां शत्रुप्रेषितजनानां स्वार्थपराणां संकुचितभावुकानां सर्वेषां शत्रूणां पराभवपूर्वकं पलायनं सिद्ध्यर्थं मामुद्दिश्य सर्वविध द्रोह विद्रोहकारकानां अनर्थकारकानां दूषकानां निन्दकानां कुमतीनां कुतार्किकानां कुत्सितानां प्रतिवादीनां च सर्वेषां सर्वशत्रु जनानां वाक्चित्त चक्षुः जिह्वा गला हृदय चेष्टादिषु भयकंपन तिरस्करण पराभवादि संभवद्वारा शत्रुनिग्रहार्थं सर्वबाधा निवृत्त्यर्थं सर्वामय निवृत्त्यर्थं सर्वविषबाधा निवृत्त्यर्थं सर्व दुःस्वप्न दोष निवृत्त्यर्थं सर्वग्रहबाधा निवृत्त्यर्थं मामुद्दिश्य संभवित परमंत्र परयंत्र परतंत्र परकृत्यादि कृत्यादि सकल क्षुद्र प्रयोगादीनां निवृत्त्यर्थं सर्वारिष्ट मम शुभमंत्र स्वयंत्र स्वतंत्र स्वकृत प्रयोगादीनां सफलीकरणद्वारा सकल श्रेयो मम सकल जीवनोन्नति संप्राप्ति पूर्वकं सर्वतोमुख अभिवृद्ध्यर्थं समस्त दारिद्र्यबाधा ऋणबाधा निवृत्त्यर्थं समस्त दुष्टारिष्ट पीडा परिहारार्थं सर्वबाधा परिहारार्थं सर्व
अलक्ष्मी दोष परिहारार्थं मम गृहे अखंड धन कनक वस्तुवाहन रजित कनक भोग भाग्य वस्तु संप्राप्ति अर्थम विशेष भू संपत्ति गृह संपत्ति वाहन संपत्ति प्राप्ति द्वारा इत्यादीनां सकलैश्वर्य समृद्ध्यर्थं मम गृहे अष्टैश्वर्य भोग समेतां श्री महालक्ष्मी अष्टलक्ष्मी समेतां सर्वलक्ष्मी समेतां शाश्वत चिरनिवास नित्यनिवास सिद्ध्यर्थं मम नानाविध भोग भाग्य सौख्य सौमनस्य सौभ्रातृत्व सामरस्यादि विमल सकल जन्मराशि जन्मलग्न वशात् नामनक्षत्र नामराशि नामलग्न वशात् जन्मजातकरीत्या गोचाररीत्या ये ग्रह गतिभिः दोषस्थित ग्रहाः समस्तत्तत् ग्रहदोष परिहारार्थं श्रीमदादित्यादि नवानां ग्रहाणां आनुकूल्य फलसिद्ध्यर्थं आदित्यादि नवग्रहाणां मध्ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः येषां विषमदृष्टि पात दोष निवृत्त्यर्थं तैस्तैः सूचिष्यमान क्रियमाण हरिष्यमाण सर्वारिष्ट परिहारार्थं सर्व आपत्ति निवृत्त्यर्थं सर्वे ग्रहाणां एकादश शुभस्थान फलसंपत्ति प्राप्त्यर्थं नवचंडी पारायण संकल्पित प्रकारेण पारायण अनंतरम यथाशक्ति विशेषतः श्रीचंडी महायागाख्यं कर्म हरिष्यमाणः ఇప్పుడు మీ ఇప్పటిదాకా మీరు ఏం చేస్తే హోమాలు చేశారు ఈ పంచమండపారాధనతో చేసింది ఒక యాగంతో యాగ ఫలితాన్ని ఇస్తుంది ఒక యాగం చేసిన ఈ ఆరాధన పురస్సరం విశేషతః శ్రీ వాస్తు మండల ఆరాధన పురస్సరం విశేషతః శ్రీ క్షేత్రపాలక మండల ఆరాధన పురస్సరం మధ్యే విశేషతః సర్వతో భద్రమండల దేవత ఆవాహన ఆరాధన పూర్వకం శ్రీ చండికా మహాచండి మహాదుర్గా పరమేశ్వరి విశేష పూజాం కరిష్యమాణః తత్తత్ ఆవాహిత దేవత ప్రీత్యర్థం తత్తద్దేవత హవన పూర్వకం మహాచండి హవన కర్మ హరిష్యమాణః తదంగత్వేన తదాదౌ నిర్విఘ్నేన హరిసమావాప్త్యర్థం శ్రీ మహాగణాధిపతి పూజాం కరిష్యే తదంగ కరిష్యే ఆ కలశానికి గంధము కుంకుమ
रुद्रसमाश्रितः मूले पुत्रश्चिदो ब्रह्म मध्यसामवेदोऽप्यदर्पणः अंगैश्च सहिताः सर्वे कलशाम्बसमाश्रिताः आकलशेषु शुद्धापतिपवित्रे परिषज्यते उत्सेर्यज्ञेषु वर्धते नमः नमाभो अमृतमापस्सम्राडाभो विराडापस्वराडापश्चन्दारुष्याभो ज्योतिरुष्याभो युजोगुष्यापस्सत्यमापस्सर्वा देवताभो गोर्भुवस्तु वराभवों गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याताः पंचगंगाः प्रकीर्तिताः आयान्तु देवपूजार्थं कलश देवञ्च आत्मानं प्रोक्ष्य आहं करिष्ये बिम्बे श्री महागणाधिपतिं शान्तं सायुधं सवाहनं प्राणप्रतिष्ठापनं कुर्यात् प्राणानेव यथास्थानं पक्वयते श्री महागणाधिपते आवाहितो भव स्थापितो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं गुरुर् नक्षत्रवेण्डि स्थिरासनमोघविध्वंसन विचक्षणं विघ्नान्धकारभास्वन्तं विघ्नराजमहं भजे ध्यायामि नक्षत्र आवाहयामि स्वर्णसिंहासमर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि आपोहिष्टामयोभवस्थानो ऊर्जेदधातना महेरणाय चक्षसे योगस्वतमोरधस्तस्य भाजयदेहनः उषधीरक्षयाय जन्मधा आपो जनेधाजनः श्री महागणाधिपतये नमः दिव्यश्री चन्दनं समर्पयामि हरिद्राचूर्ण कुङ्कुमवलेपनं ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम मध्यराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम फालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम सूर्यकर्णाय नमः ओम हिरण्यम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम श्री कुमारगुरवे नमः ओम सर्वसिद्धिप्रदायकाय श्री महागणाधिपतये नमः नानाविध परिमलपत्रपुष्पाक्षतां समर्पयामि धूपं गणस्पत्य भवेत् दिव्ये नानागन्धे सुसंयुतः आभ्यर्यस्तवैवर्णं धूपोदमसुरस्थितं श्री महागणाधिपतये नमः धूपमाघ्रापयामि धूपदीपानन्तरं राज्यं महाराज्यमाधिपत्यमयं सन्ततश्रेरस्तु समस्त सन्मङ्गलानि भवन्तु नित्ये नमः दिव्यमङ्गलानन्दनीराजनन्दरशय्यां दिव्यमङ्गलानन्दनीराजनन्दरशय्यास्तुते अनया ध्यानावाहनं नक्षत्र చేతిలో పట్టుకొని కాస్త నీళ్లు వేసుకోండి पूजितं मया देव परिपूर्णं तदस्तुते अनया ध्यान आवाहनादि षोडश उपचारपूर्वक पूजया च भगवान् सर्वात्मकः श्री महागणाधिपति स्वामी सुप्रीतः सुप्रसन्नः वरदो भवतु नमस्करोमि मम अनुकोंडि नमस्कारान् महागणाधिपति सिद्धिरस्तु शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति नमामि तं विनायकं न चेतरातिभीकरं नवोदितार्क भास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरं तनोति भाजनं पुरादिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं
व्युपैति सुचिराद् ओम गणनाथ सरस्वती शुक्रो बृहस्पति पंचैतानि स्मरे नित्यं वेदवाणी प्रवर्धते। श्री सिद्धि बुद्धि समेत श्री वर सिद्धि विनायक क्षिप्र प्रसाद लक्ष्मी गणपतये नमो नमः। ओम प्रार्थना पूर्वक संदेहनागम महिमान संदेह तपूर्वे साध्यासन्ति देवाः श्री महागणाधिपतये नमः। यथास्थानं प्रवेशयामि शोभनार्थे। ओम महाकालाय नमः। महाकालमावाहयामि स्थापयामि पूजयामि। ओम प्रजापतेर्पदेदान्यो विश्वाजातानि परिता बभूव यत्कामास्ते दुहमस्तन्नो अस्तु भजग्दुस्याम पतयोर ईणाम्। ओम सप्त प्रजापतिभ्यो नमः। सप्त प्रजापतीन् आवाहयामि स्थापयामि पूजयामि। ओम तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। ओम दुर्गायै नमः। निदधे पदं समूढमस्य बाहुं सुरे। ओम श्री महाविष्णवे नमः। श्री महाविष्णुमावाहयामि स्थापयामि पूजयामि। ओम उपहूताः पितरो ये मघासु मनोजवसः सुहृदः सुहृत्याः तेनो नक्षत्रेह ममाकर्ष्टाः सदाभिर्यज्ञं प्रगतिं जुषन्ताम्। ओम स्वधायै नमः। स्वधामावाहयामि स्थापयामि पूजयामि। ओम येते सहस्रमकुटुम्बानां मृत्युवर्त्यस्कम् ज्येष्ठराजन् ब्रह्मणां ब्रह्मणस्पत आश्रवन्नोदिभिः सादरम्। श्री महागणाधिपतये नमः। श्री महागणाधिपमावाहयामि स्थापयामि पूजयामि। ओम आपो अद्यान्वचा उषगुम्रसेन समस्वरिक्ष्महि पतवृद्गणेभ्यो नमः। सप्तमरुद्गणान् आवाहयामि स्थापयामि पूजयामि। ओम अहीत्यौ पृथिवी च नजिमं यज्ञं विमिक्षताम् विकृतान्नो भरीमभिः। ओम पृथिव्यै नमः। पृथिवीमावाहयामि स्थापयामि पूजयामि। ओम इमं मे गंगे यमुने सरस्वती शुद्धुद्रिस्तोमं सचकापरुष्णिज असिक्निजा मृदुवृधे तस्तयार्जीकीये शुरुह्या सुषोमया। गंगादि सर्वतीर्थेभ्यो नमः। गंगादि सर्वतीर्थेभ्यः आवाहयामि स्थापयामि पूजयामि। ओम समुद्राय वरुणाय सिन्धूनां पतये नमः। नदीनां सर्वासां पित्रे दुहुता विश्वकर्मणे विश्वाहामर्त्यगुंहविः। ओम सप्तसागरेभ्यो नमः। सप्तसागराणामाहयामि स्थापयामि पूजयामि। ओम कश्यपोष्टमः समः मेरुं न जहाति। ओम मेरवे नमः। मेरुमावाहयामि स्थापयामि पूजयामि। ओम अगतो हैव भवति। ओम गदायुधाय नमः। गदायुधमावाहयामि स्थापयामि पूजयामि। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् धनान् मृत्योर्मुक्षेयमां ददात्। ओम शूलायुधाय नमः। शूलायुधमावाहयामि स्थापयामि पूजयामि। ओम महापुण्येन्द्रो वज्रबाहुः षोडशी शर्वगच्छतु स्वस्तिरो भगवा करोतु हन्तु पाप्मानं योऽस्मान् द्वेष्टि। ओम वज्रायुधाय नमः। वज्रायुधमावाहयामि स्थापयामि पूजयामि। ओम कर्म च मे शक्तिश्च मे अर्थश्च एवश्च मे। ओम शक्त्यायुधाय नमः। नित्यायुधमावाहयामि स्थापयामि पूजयामि। ओम क्रीतस्सोमे वैत्रवरुणाय दण्डं प्रयच्छति। ओम दण्डायुधाय नमः। दण्डायुधमावाहयामि स्थापयामि पूजयामि। ओम खट् फट् जहि छिन्दी भिन्दी हन्दी कटु इति वाचः क्रूराणि। ओम खड्गायुधाय नमः। खड्गायुधमावाहयामि स्थापयामि पूजयामि। ओम अंकुशाय नमः। अंकुशमावाहयामि स्थापयामि पूजयामि। ओम अभित्वा गौतमा गिरा जातवेदो विजर्षणे जुम्नैरभिप्रणो सुमः। ओम गौतमाय नमः। गौतममावाहयामि स्थापयामि पूजयामि। ओम अभिन्दन्ते अतिहितं यदासीत् यज्ञस्य धाम परमं गुहायतु धातुर्ज्युता आनासविदुश्च विष्णोर्भरद्वाजो
जगति विश्वामित्रा जमदग्नि दमे ओम जमदग्नये नमः जमदग्नमावाहयामि स्थापयामि पूजयामि ओम श्रुत्यं चोमादक्ष ओम स्वर्पानो रथयन्द्रमाय अवोदिवो परमाण आवहन्नो ऊर्ध्वं सूर्यं तमसावप्रतेन तुरीयेण ब्रह्मन् यद्रुवता कुम्भरुणिषट्कृत्तिकामुख्ययोगं वहन्ति जमस्माकमेतत्वष्टमी ओम अरुन्धती देव्यै नमः अरुन्धती देवीमावाहयामि स्थापयामि पूजयामि ओम ओम ब्रह्मणे नमः ब्रह्माणमावाहयामि स्थापयामि पूजयामि ओम अम्बे अम्बाल्यम्बिके नमस्पति अष्टापदी नवपदी बभूषि सहस्राक्षरम् अस्य यज्ञस्य सुकृतम् तद्रुद्राय प्रचेतसे मीहिष्टमाय दद्यसे वोचेमसन्तमं भागे त्रिकोणाकारमण्डले भगवन्तम् अङ्गारकग्रहदेवतामावाहयामि स्थापयामि पूजयामि ओम इदं विष्णुर्भुजगणवे वेदानधने पदं समूढमस्य वागुंसुरे ओम सहस्रशीरुडा गुरुडा पूजयामि ओम शुक्रन्ते अन्यज्जजन्ते अन्यद्विषुरूपे अहनीज्जौरिवासस्वधावो भद्रादे पुरन्ने हरादरस्तु ओम इंद्राणि मासुरारिडु पत्नी भावश्रवम् यमगुं यज्ञो गच्छत्यज्ञदूतो अलङ्कृतः ओम प्रजापतेन त्वदेजान्यो विश्वाजातानि परिधा बभूव यत्कामास्तेजोमस्तन्नो अस्तु वयद्गुस्याम पतयोरयीणाम् अधिप्रत्यदु देवता सहित सूर्यग्रहस्य पश्चिमदिग्भागे धनुराकारमण्डले भगवन्तं शनैश्चरग्रह देवतामावाहयामि स्थापयामि पूजयामि भगवन्तं राहुग्रह देवतामावाहयामि स्थापयामि पूजयामि ओम केतुं करुणवन्न केतुवेवेडो मणिया अपेडदे समुषत् केतुगण देवतामावाहयामि स्थापयामि पूजयामि सूर्यादि नवग्रह देवताभ्यो नमः आवाहयामि स्थापयामि पूजयामि प्रभात योगिनी योगिनी नमः ओम सिद्धियोगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम माहेश्वर्यै नमः ओम माहे स्थापयामि पूजयामि ओम कालरात्र्यै नमः ओम कालरात्रि योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम निशाकर्यै नमः ओम निशाकरी योगिनी देवतामावाहयामि ओम सिद्धवैतालिका योगिनी मावाहयामि स्थापयामि पूजयामि ओम ह्रींकारयै नमः पूजयामि ओम शुष्कांग्यै नमः ओम शुष्कांगी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम नरभोजिन्यै नमः ओम नरबोधिनी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम फेत्कार्यै नमः ओम फेत्कारी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम वीरभद्रायै नमः ओम वीरभद्रा योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम धूम्राक्ष्यै नमः स्थापयामि पूजयामि ओम घोर देवतामावाहयामि स्थापयामि पूजयामि ओम विशालाक्ष्यै नमः ओम मंत्रवाहिनी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम विशालारूप्यै नमः ओम कार्मुकी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम व्याघ्र्यै नमः ओम व्याघ्री योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम महाराक्षस्यै नमः ओम महाराक्षसी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम प्रेतभक्षिण्यै नमः ओम प्रेतभक्षिणी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम धूर्जट्यै नमः ओम धूर्जटी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम सिद्धिप्रदायै नमः ओम सिद्धिप्रदा योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम जयायै नमः ओम विजयायै नमः ओम विजया योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम अजितायै नमः ओम अजिता ओम लक्ष्मीमावाहयामि स्थापयामि पूजयामि ओम वैष्णव्यै नमः ओम वैष्णवी योगिनी देवतामावाहयामि स्थापयामि पूजयामि ओम पार्वत्यै नमः पार्वती योगिनी देवतामावाहयामि स्थापयामि पूजयामि
चतुष्षष्टयोगिनी देवताभ्यो नमः आवाहयामि स्थापयामि पूजयामि ततः वास्तुमण्डलार्चनं करिष्ये लक्ष्मीम् आवाहयामि स्थापयामि पूजयामि ओम यं यशोवत्यै नमः यशोपतीम् आवाहयामि स्थापयामि पूजयामि ओम कान्तायै नमः कान्ताम् आवाहयामि स्थापयामि पूजयामि ओम सुप्रियायै नमः ओम सुप्रियाम् आवाहयामि स्थापयामि पूजयामि ओम विमलायै नमः ओम विमलाम् आवाहयामि स्थापयामि पूजयामि ओम श्रियै नमः ओम श्रीम् आवाहयामि स्थापयामि पूजयामि ओम सुभगायै नमः ओम सुभगाम् आवाहयामि स्थापयामि पूजयामि ओम सुमत्यै नमः ओम सुमतीम् आवाहयामि स्थापयामि पूजयामि ओम धन्यायै नमः ओम धन्याम् आवाहयामि स्थापयामि पूजयामि ओम प्राणायै नमः ओम प्राणाम् आवाहयामि स्थापयामि पूजयामि ओम विशालायै नमः ओम विशालाम् आवाहयामि स्थापयामि पूजयामि ओम स्थिरायै आवाहयामि स्थापयामि पूजयामि ओम अमेरिका मेल पर्जन्यो वर्णद वरेण्यो नमोषधयः पज्यन्ताम् योगक्षेमो नः कल्पताम् पर्जन्यमनुमदन्तु देवाः ओम जयन्ताय नमः जयन्तम् आवाहयामि स्थापयामि पूजयामि ओम तरणिर्विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् उपयाम गृहीतोऽसि सूर्यायत्वा भ्राजस्वतयोनि सूर्यायत्वा भ्राजस्वते सूर्याय नमः सूर्यम् आवाहयामि स्थापयामि पूजयामि ओम अर्धकं सत्यं परं ब्रह्म पुरुषजानविः विशस्त्वा सर्वा वाञ्छन्तु माद्भद्राष्ट्र मति बृषतु पुरुषाय नमः वृषम् आवाहयामि स्थापयामि पूजयामि ओम ऊर्ध्वभूषणपुतयदिष्टा देवो न सविता ऊर्ध्वो वाजस्य जनिता स्थापयामि पूजयामि ओम यमाय सोमकुं सूत यमाय जुहुताहविः यमकुं हरिग्नो गच्छत्यग्निदूतो गणपतये नमः गणपतिम् आवाहयामि स्थापयामि पूजयामि पुरो निपुरो देवरं यज्ञिष्टा लोकात् प्रणुदात्वमस्मात् असुराय नमः असुरम् आवाहयामि स्थापयामि पूजयामि ओम यायुषपो यादुधानान यदक्षवृत्तमनुदत्तमेतदु नेन्नरुणान्नभजित्समानो यमस्य लोके अधिरज्जुराय पापाय नमः पापम् आवाहयामि स्थापयामि पूजयामि ओम द्यौर्नः पिता पितृयाच्चम्भवासि जामि विद्वानाविवित्सि लोकात् यत्र सुहार्दसुकृते मदन्ते विहाय रोगं कन्वा आगुस्वायां रोगाय नमः रोगम् आवाहयामि स्थापयामि पूजयामि ओम अहिरिव भोगैः पर्येति बाहुं जाजाहेतिं परिबाधमानः स्तग्ध्वा विश्वार्पुराणि विद्वान् पुमान् पुमान् संपरिबाध विश्वदः हरिर्बुद्धनयाय नमः अहिर्बुद्धिम् आवाहयामि स्थापयामि पूजयामि ओम अवतत्यधनुस्त्वगुं सहस्राक्षशते हृदे निशीर्य दिव्यानां मुखाशवोनः सुमना भव मुख्याय नमः मुख्यम् आवाहयामि स्थापयामि पूजयामि यथा नश्यमसद्विपादे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादुरं भल्लाटाय नमः भल्लाटम् आवाहयामि स्थापयामि पूजयामि ओम त्वं सोमः प्रतिकितो मदयामि ओम सतमादोद्युम्निनीरूर्जयेत अनिभृष्टा अपस्सुभो वसानः अस्त्यासु चक्रे वरुणः सदस्तमपं शिशुः आपवत्साय नमः आपवत्सम् आवाहयामि स्थापयामि पूजयामि ओम अर्यमायाति वृषभस्तु विष्मान् दादावसूनां पुरुहूतो नमः अर्यं नमावाहयामि स्थापयामि पूजयामि ओम हस्त आधाय सतिता विप्रदभृगं हिरण्यजीं तया ज्योतिरजस्रमदग्निं खात्वेन आभरानुष्टुभेन त्वा छन्दसापदेङ्गिरस्वतु सावित्राय नमः सावित्रमावाहयामि स्थापयामि पूजयामि ओम विश्वान मवसर्जनाय यां त्वा जनो भूमिरिति प्रबन्धते निर्ऋतिं त्वाहं परिवेद विश्वतः पापराक्षस्यै नमः पापराक्षसीम् आवाहयामि स्थापयामि पूजयामि ओम यत्र तस्करां उत अणुभ्यासि पिलिपिला पिलिपिच्छाय नमः पिलिपिच्छमावाहयामि स्थापयामि पूजयामि ओम इंद्रं वो विश्वदस्पदिहमवजरेभ्यः अस्माकमस्तु देवः इंद्राय नमः इन्द्रमावाहयामि स्थापयामि पूजयामि ओम अग्नये नमः अग्निमावाहयामि
ఏదైనా వేయవచ్చు. ఇప్పుడు మీరు నీటితో చేస్తున్నారు కాబట్టి ప్రసన్న లక్ష్మి గారు అమ్మవారి యొక్క అనుగ్రహంతో వారు బాగుంటే వారి చుట్టూతా విశేషమైనటువంటి దృఢ దీక్ష సంకల్ప దీక్షతో అమ్మవారి యొక్క అనుగ్రహం మీరు పొంది ఎంతో మందికి మీ ద్వారా మంచి జరగాలని కోరుకుంటాం తల్లి. శుభం తల్లి. क्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम अक्षाभिदाय नमः. ओम अक्षाभिर्क्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम कूष्मांडाय नमः. ओम कूष्मांडक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम वारुणाय नमः. ओम वारुणक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम बाहु. ओम लिप्तकाय नमः. ओम लिप्तकक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम लीलालोकाय नमः. पूजयामि ओम दिव्यकायाय नमः. ओम दिव्यकाय क्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम कंबलाय नमः. ओम कंबलक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम क्षोभणाय नमः. ओम क्षोभणक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम घंटाभिदाय नमः. ओम घंटाभिदक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम स्थापयामि पूजयामि ओम क्रतवे नमः. ओम क्रतुक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम घंटेश्वराय नमः. ओम घंटेश्वरक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम विटंकाय नमः. ओम विटंकक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम गणबन्धक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम डामराय नमः. ओम डामरक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम डुंडिकर्णाय नमः. ओम डुंडिकरणक्षेत्रपालमावाहयामि स्थापयामि पूजयामि ओम स्थविराय नमः. स्थविरक्षेत्रपालमावाहयामि स्थापयामि पूजयामि महालक्ष्मी महाकाली महासरस्वती स्वरूपिणी सर्वमंगलाधिष्ठात्री श्री महाचंडी वरदेवतामावाहयामि स्थापयामि पूजयामि नमस्कारो देवताभ्यः सहिता सर्वतो भद्रमंडलस्थिता श्री महालक्ष्मी महाकाली महासरस्वती स्वरूपिणी चंडी पराभट्टारिका देवता प्राणप्रतिष्ठापनं कुर्यात् तल्ली ఈ కలశం మీద బోలించి పెట్టుకోండి. ఓం అసునే దేవనరస్మాసు చక్షుః పునః ప్రాణమిహనః దేహి భోగం జోక్పస్య మసూర్యవచ్చరుంద మనుమతే మృడయాన స్వస్తి అమృతం వై ప్రాణామృతమాపః ప్రాణానేవ యథాస్థాన ఉపహ్వయతే శ్రీ మహాలక్ష్మి మహాకాళి మహాసరస్వతి స్వరూపిణి శ్రీ చండీ పరాభట్టారికాంబికాయ నమః ఆవాహితో భవ ఆవాహిత భవ సర్వాభ్యో దేవతాభ్య సహిత ఆవాహిత భవ స్థాపిత భవ వరదా భవ సుముఖ భవ సుప్రసన్నా భవ స్థిర పరిఘాం చూలం భుషుండీ శిరః శంఖం సందదతీం కరైస్త్రినయనాం సర్వాంగ భూషావృతాం నీలాశ్మచ్యుతిమాస్య పాదదశకాం సేవే మహాకాళికాం యామస్తం స్వవిదేహనో కమలహో హంతుం మధుం కైటభం అక్షస్యత్పరశుం గతేషు పురుషాం పద్మందం కుండికాం దండం శక్తిమసించ చర్మజలజం ఘంటాం శురాభాజనం శూలం పాశ సుదర్శనే చ దదతి హస్తే ప్రభాం సేవే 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 సైరిభమర్దినీమిహ మహాలక్ష్మీ సరోజస్థితా ప్రార్థనా పూర్వక నమస్కారం సమర్పయామి. నమస్తే శంకర ప్రియే ఓం ఐం హ్రీం క్లీం చాముండాయై విచ్చే దుర్గా క్షమా శివాధాత్రి స్వాహా స్వధా నమోస్తుతే ఓం ఐం హ్రీం క్లీం నమోస్తుతే ఓం ఐం హ్రీం క్లీం చాముండాయై విచ్చే శ్రీ మహాకాళి శ్రీ మహాలక్ష్మి శ్రీ మహాసరస్వతి స్తోత్రయామి ఓం ఐం హ్రీం క్లీం చాముండాయై విచ్చే శ్రీ మహాలక్ష్మి శ్రీ మహాకాళి శ్రీ మహాసరస్వతి స్తోత్రనే నమః ఔజ శ్రీ మహాజపాన్ రక్షణో దేవసోమ శ్రీ మహాలక్ష్మి శ్రీ మహాకాళి శ్రీ మహాసరస్వతి స్తోత్రనే ఈశ్వరి
మిత్రేశమయి షష్ఠీశమయి బుద్ధీశమయి చర్యానాతమయి లోపాముద్రామయి అగస్త్యమయి కాలతాపనమయి ధర్మాచార్యమయి ఆనందమయి అణిమా సిద్ధే లహిమా సిద్ధే గరిమా సిద్ధే మహిమా సిద్ధే ఈశిత్వ సిద్ధే వశిత్వ సిద్ధే ప్రాధాన్య సిద్ధే భుక్తి సిద్ధే ఇచ్ఛా సిద్ధే ప్రాప్తి సిద్ధే సర్వకామ సిద్ధే బ్రాహ్మీ మాహేశ్వరి గౌమారి వైష్ణవి వారాహి మాహేంద్రి చాముండి మహాలక్ష్మి సర్వ సంక్షోభిని సర్వవిద్రావిని సర్వాగర్భిణి సర్వవశంకరి సర్వం సర్వస్తంభిని సర్వజృంభిని సర్వవశంకరి సర్వరంజని సర్వోన్వాదిని సర్వార్థసాధికే సర్వస్వరి మోదిని విమలే అరుణే జయిని సర్వేశ్వరి కౌళిని సర్వరోగహర చక్రస్వామిని రహస్యయో ఓం దేవతాభ్యో నమః ధూమాగ్రాపయామి దేవతాభ్యో నమః శ్రీ క్షేత్రపాల మండలస్థిత సర్వాభ్యో దేవతాభ్యో నమః శ్రీ యజ్ఞరక్షక ఓం సమానేశ్వర ఓం బ్రహ్మణేశ్వర మధ్యే మధ్యే భగవాన్ సమర్పయామి హస్తో వృక్షాళయామి పాదో వృక్షాళయామి శుద్ధ ఆచమనీయం సమర్పయామి సమాజం తాంబూలం ప్రతిగృహ్యతాం శ్రీ మహాలక్ష్మి శ్రీ మహాకాళ శ్రీ మహాసరస్వతి अस्यास्ते देवीष्टके विथे महविषापजं विष्णुक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि मृत्तिके हनभयपापं यन्मया दुष्कृतं कृतं मृत्तिके आनन्दजोलनाविधपरिमलपत्रपुष्प आत्मप्रदक्षिणत्रयनमस्कारं समर्पयामि पुनः पूजनं निर्णयामि गीतं श्रावयामि आनन्दोलिकानारोह यस्या स्मृत्या गणामोक्त्या तपः पूजा क्रियादिषु गुणं सम्पूर्णं क्रियाहीनं भक्तिहीनं महेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु ते मया संकल्पित आचरित श्री भुवनेश्वरी यंत्रार्चन महाविद्या हवनांग पूर्वक श्री महाचंडी पारायण हवनांग पूर्वक पंचमंडल देवता आराधना अर्चनेन भगवती सर्वात्मिके सर्वं श्री उमा परब्रह्म दिव्य चरणारविंद अर्पणमस्तु आनंदम शांति जीवनम श्रियं सौख्यं च मे देहि नमोस्तु परमेश्वरी जगदीश्वरी कार्यसिद्धिं जयं कीर्तिं लाभं भाग्यं शुभानि च सौभाग्यं सर्वसंपत्तिं देहि मे परमेश्वरी मम प्रार्थना नमस्कारा समर्पयामि मम इष्टं दत्वा अरिष्टं भञ्जय अभीष्टं प्रयच्छ भगवती मम मया संकल्पित चंडी हवना कार्यं निर्विघ्नेन परिसमाप्तिं कुरु तथा श्री भुवनेश्वरी महायंत्र
మహాయంత్ర అర్చన అర్చన భువనేశ్వరి భువనేశ్వరి మహావిద్య మహావిద్య హవనంచ హవనంచ కార్యం కార్యం నిర్విఘ్నేన నిర్విఘ్నేన దిగ్విజయేన దిగ్విజయేన పరిపూర్తిం కురు కురు నమస్కరోమి నమస్కరోమి. ప్రసాదం సరసా గృహ్ణామి. ఒక పుష్పం తీసుకుని సార్. ఓం పర్యాప్త్యానందరాయాయ సర్వస్యాప్త్యై సర్వస్యజిత్యై సర్వమేవ తేనాప్నోతి సర్వం జయతి శతమానం భవతి సతీ రోచనో రోచమానశోభనశోభమానః కళ్యాణః. శ్రీ మహాలక్ష్మి శ్రీ మహాకాళి శ్రీ మహాసరస్వతి స్వరూపిణి జగదంబా శ్రీ చండీ దుర్గా పరదేవత పరిపూర్ణానుగ్రహ సిద్ధిరస్తు తదాస్తు.